वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे ङेर्यः बहुवचने झल्येत् ह्रस्वनद्यापोनुट् इति सूत्राणि पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः ङेर्यः, ङेः सप्तमी एकवचनं ग्राह्यं वा अथवा चतुर्थ्येकवचनं वा इति अत्र संशयः। व्याख्यानात् विशेषप्रतिपत्तिः, चतुर्थ्येकवचनस्यैव अत्र ग्रहणम् इति। द्वितीयः अंशः सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य रामाय, तत्र सन्निपातपरिभाषाविरोधात् कथं सुपि च इति सूत्रेण दीर्घः प्रवर्तते इति विचारः। तृतीयः अंशः बहुवचने झल्येत् इति। एत्वं विधीयते झलि बहुवचने उभयोरपि सप्तम्यन्तत्वेन तदादिविधिः। झलादौ बहुवचने परे अदन्तस्य अङ्गस्य एत्वम् इति। रामेभ्यः अत्र बहुवचने झलीक्, बहुवचने झलीट् इति न्यासः कुतो न कर्तव्यः इति प्रश्नः उदेति। तस्य समाधानं पाठ्यांशे विव्रियते। पञ्चमः अंशः ह्रस्वनद्यापोनुट् इति सूत्रस्य व्याख्यानम्। अन्तिमः अंशः ह्रस्वग्रहणस्य आवश्यकता अस्ति वा न वा इति विचारः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः ङेर्यः, ङेः यः अदन्तादङ्गात् परस्य ङेः यादेशः विधीयते। अत्र चतुर्थ्येकवचनस्य ग्रहणं न तु सप्तम्येकवचनस्य इति व्याख्यानप्रदर्शनपूर्वकं विवरणम्। ततः सन्निपातपरिभाषाविरोधात् कथं दीर्घः, कुत्र रामाय। रामाय इत्यत्र सन्निपातलक्षणो विधिरनिमित्तं तत्परिभाषाविरोधेन दीर्घः कथं भवति इति प्रश्नः। कष्टाय क्रमणे इति कष्टाय सुपि चेति दीर्घः तत्र कृतः। तन्निर्देशबलात् इयं परिभाषा अनित्या इति ज्ञाप्यते। बहिरङ्गासिद्धत्वेन सन्निपातविघात एव नास्ति, अतः परिभाषाविरोधः नास्ति किल इति विचारः अन्यः विषयः। ततः आतिदेशिकसन्निपातविघाताभावमादाय, अर्थात् पूर्वं किमुक्तम् असिद्धं बहिरङ्गमन्तरङ्गे इत्युक्तं किल, तस्मिन् सन्दर्भे उच्यते आतिदेशिकसन्निपातविघाताभावमादाय तत्परिभाषायाः नाम सन्निपातपरिभाषायाः अप्रवृत्तिवचनं न युक्तम् इति तस्य विचारः प्रवर्तते। ततः बहुवचने झल्येत्, झलि इति कुतः उपात्तम् इत्युक्तौ रामाणां, रामा आम् षष्ठी बहुवचनम्। तत्र यदि झलीति पदं न स्यात् तर्हि तत्रापि रामाणां नुडागमः, तत्रापि एत्वं प्रसज्येत। बहुवचने झल्येत्, झल्येत् इत्यस्य स्थाने झलीक् अथवा झलीट् इति न्यासः कुतः कर्तुं न शक्यते इति विचारः। अनन्तरं रामात्, तत्र
ज्यस्त्वं चर्त्वं नाम ज्यस्तु अचर्त्वे इति पदविभागः ज्यस्त्व चर्त्वे ज्यस्त्वं बाधित्वा चर्त्वं चर्त्वस्य वैकल्पिकत्वेन तदभावपक्षे ज्यस्त्वं इति ह्रस्वनद्यापोनुट् इति सूत्रस्य व्याख्यानम् अत्र ह्रस्वग्रहणं कार्यं वा न वा इति विचारः प्रवर्तते ङेर्यः ङेः यः इति पदविभागः ङेः ङे इति एकारान्तात् ङेः षष्ठ्येकवचनम् एवं ङि इति इकारान्तादपि षष्ठ्येकवचनं ङेः अर्थात् ङेः इचनेन ङे इति चतुर्थ्येकवचनम् एवं ङि इति सप्तम्येकवचनम् उभयमपि तत्र ग्रहीतुं शक्यते संशयः चतुर्थ्येकवचनस्य ग्रहणं वा उत सप्तम्येकवचनस्य वा इति संशयः यत्र संशयः भवति तन्निवृत्तिः कस्मात् भवति व्याख्यानात् किल व्याख्यानाद्विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति प्रथमा परिभाषा परिभाषेन्दुशेखरे उक्ता वर्तते व्याख्यानात् विशेषप्रतिपत्तिः यत्र संशयः जायते संशयनिवृत्तिः व्याख्यानात् इति प्रकृते व्याख्यानात् चतुर्थ्येकवचनस्य ग्रहणं न तु सप्तम्येकवचनस्य ङित्वात् ङे इति ङित्वं ङित्वात् घेर्ङिति इत्यादिकम् इत्यादीनि कार्याणि तत्र सिद्ध्यन्ति अङ्गस्य ङेर्यः इति अङ्गाधिकारस्थम् अङ्गस्य इति अधिक्रियते पञ्चम्यन्ततया विपरिणम्यते एवञ्च अतः इति अङ्गस्य इत्यस्य विशेषणम् विशेषणत्वात् तदन्तविधिः अदन्तादङ्गात् परस्य इति अत्र पूर्वं किमुक्तं व्याख्यानात् चतुर्थ्येकवचनस्य इत्युक्तं तत्र प्रमाणं व्याख्यानं किम् इति परिशीलनीयं यदि उभयोः नाम सप्तम्येकवचनस्य चतुर्थ्येकवचनस्य उभयोः ग्रहणं स्यात् तर्हि उत्तरसूत्रं सर्वनाम्नस्मै इति तत्र तदनुवृत्य कस्य ङेः इति पदस्य अनुवृत्य उभयोरपि ग्रहणं सिद्ध्यति तर्हि को वा विशेषः इति विचारणीयम् एवञ्च इदानीं ङेः इति पदम् उत्तरसूत्रे अनुवर्तते तथा च सर्वनाम्नस्मै ङसिंयोः स्मात्स्मिनौ इति सूत्रयोः स्थाने सर्वनाम्नः स्मै स्मिनौ ङसेः स्मात् तदेव भवतु एवमेव न्यासः भवतु सर्वनाम्नः स्मै स्मिनौ ङेर्यः तन्मा तत्र ङेर्यः इति सूत्रात् ङेः ङेः इत्युक्तौ चतुर्थ्येकवचनम् एवं सप्तम्येकवचनम् एवञ्च यदा स्मै सर्वनाम्नस्मै तत्र स्मै सिद्ध्यति एवं ङसिंयोस्मात्स्मिनौ स्मिन् अपि सिद्ध्यति कुतः ङे ङि अतः सर्वनाम्नस्मै स्मिनौ एवं ङसेः स्मात् ङसिंयोस्मात्स्मिनौ स्मात् अपेक्षते किल एवञ्च सर्वनाम्नस्मै ङसिंयोस्मात्स्मिनौ इति सूत्रयोः स्थाने सर्वनाम्नः स्मै स्मिनौ ङसेः स्मात् इति न्यासेनैव सिद्धे ङसिंयोः इति सूत्रे निग्रहणं कृतं ङसिंयोः निग्रहणरूपात् व्याख्यानात् अत्र ङेर्यः इति सूत्रे चतुर्थ्येकवचनस्यैव ग्रहणम् इति लभ्यते इदमेव व्याख्यानं चतुर्थ्येकवचनस्य ग्रहणे प्रमाणम् रामाय
रामशब्दात् चतुर्थी एकवचनम् ङे ङेर्यः रामा य सुपिच इति दीर्घः कर्तव्यः। तस्य कोऽर्थः ययादौ सुपि परे अदन्तस्य अङ्गस्य दीर्घः, नाम ययादित्वम् आवश्यकम् एवं सुत्वञ्च आवश्यकम् दीर्घविधौ उभयमपि निमित्तम्। परन्तु सुत्वं स्थानिवद्भावेन आनेतव्यं, परन्तु निमित्तद्वयं वर्तते ययादित्वं सुत्वं। तत्र ययंशे अलाश्रयः दीर्घः भवति, एवञ्च अलाश्रये विधौ कर्तव्ये स्थानिवद्भावः न प्रवर्तते, अनल्विधौ इति निषेधः किल इति प्रश्नः क्रियते। तस्य समाधानम् उच्यते, अला स्थानी सम्बध्यते, स्थानीभूतः यः अल् स्थान्यलाश्रये विधौ कर्तव्ये स्थानिवत्व निषेधः इति। प्रकृते स्थान्यलाश्रये विधौ कर्तव्ये अर्थात् दीर्घस्य स्थान्यलाश्रयत्वं नास्ति, अतः अत्र दोषः नास्ति, सुत्वं स्थानिवद्भावेन आनेतुं शक्यते, रामाय इति सिध्यति। परन्तु अत्र अन्या शङ्का जायते, सन्निपातपरिभाषा विरोधः वर्तते, अतः दीर्घः कथम् इति प्रश्नः। सन्निपातलक्षणो विधिरणिमित्तं तद्विघातस्य इति अस्ति काचित् परिभाषा। सन्निपातलक्षणः विधिः अनिमित्तं तद्विघातस्य, सन्निपातलक्षणः लक्षणशब्दः निमित्तवाचि, सन्निपातः लक्षणं यस्य सः सन्निपातलक्षणः। विधिशब्दः कर्म किप्रत्ययान्तः, विधीयते कर्म किप्रत्ययान्तः। एवञ्च तद्विघातः, तं विहन्तीति तद्विघातः, द्वयोः सम्बन्धं निमित्तीकृत्य यत् कार्यं जायते तत् कार्यं तद्विघातककार्यान्तरस्य निमित्तं न भवति इति सन्निपातपरिभाषा वर्तते। परिभाषाविरोधात् रामाय इत्यत्र दीर्घः कथम् इति प्रश्नः। रामाय कुतः? रामा ङे अदन्तसन्निपातं निमित्तीकृत्य ङेर्यः यादेशः कृतः, एवञ्च अदन्तसन्निपातं निमित्तीकृत्य यत् कार्यं यादेशात्मकं कार्यं जातं तत् कार्यम् अदन्तसन्निपातविघातकस्य कार्यस्य, नाम किं कार्यं? सुपि च ययादौ सुपि परे अदन्तस्याङ्गस्य दीर्घः इति, सुपि चेति दीर्घस्य निमित्तं नैव भवितुमर्हति सन्निपातपरिभाषा विरोधात्। सन्निपातलक्षणः विधिः अनिमित्तम् इति किल, अतः रामाय इति स्थले दीर्घः कथम् इति प्रश्नः। तस्य समाधानमुच्यते, बहवः पाणिनीयनिर्देशाः वर्तन्ते, सुपि च इति दीर्घः तत्र कृतः, कष्टायक्रमणे इत्यादयः निर्देशाः वर्तन्ते, तत्रापि सन्निपातपरिभाषा विरोधः, तर्हि तत्रापि सुपि च इति दीर्घः कथं प्रवर्तते इति प्रश्नः जायते। तैः निर्देशैः इयं परिभाषा अनित्या, परिभाषायाः अनित्यत्वं ज्ञाप्यते। पुनः अत्र शङ्का क्रियते, भवतु तदङ्गीकरोमि, परन्तु वस्तुस्थितिः एवं वर्तते, रामा ङे ङेर्यः इति यादेशः, यादेशेन अदन्तविभक्तिसन्निपातस्य नाशः जातः। रामा ङे ङेर्यः अदन्तविभक्तिसन्निपातः, यदा यादेशः कृतः अदन्तविभक्तिसन्निपातः नष्टः, तर्हि दीर्घस्य अदन्तसन्निपातविघातकत्वं कथम्? यादेशेनैव स च जातः इति प्रश्नः आगतः।
तस्य समाधानमुच्यते सत्यं यादेशेन अदंत विभक्ति सन्निपातस्य नाशः जातः तथापि अदंतांगत्वं इति अदंतस्य अंगस्य दीर्घः स्यात् इति विशेषणत्वं अदंतांग इति विशेषणं वर्तते तस्य सन्निपातस्य सत्वात् अदंतांगत्वं इति दीर्घस्य तद्विघातकत्वं नास्ति यदि दीर्घः स्यात् अदंतांगत्वं अदंतांगत्वरूपसन्निपातस्य नाशः स्यात् अदंतांगं भज्येत नाम अंगस्य अदंतत्वं भज्येत अतः अदंतांगेति विशेषणसन्निपातस्य अत्र सत्वेन दीर्घस्य तद्विघातकत्वं तत्र दीर्घस्य तद्विघातकत्वं अर्थात् सुपिचेति दीर्घेण तद्विघातः जायते स च तद्विघातस्य निमित्तं भवितुं नार्हति अतः रामाय इत्यत्र दीर्घः कथम् इति प्रश्नः परिभाषा विरोधः नास्ति इति कश्चन आक्षिपति कथम् असिद्धं बहिरङ्गमन्तरङ्गे इति अस्ति काचित् परिभाषा अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गम् असिद्धं भवति इति प्रकृते ययादिसुपं रामाय ययादिसुपं निमित्तीकृत्य दीर्घः क्रियते अतः दीर्घस्य परनिमित्तकत्वं परनिमित्तकत्वेन दीर्घस्य बहिरङ्गत्वं यादेशस्य अन्तरङ्गत्वं यादेशदृष्ट्या बहिरङ्गस्य दीर्घस्य असिद्धत्वम् अतः पुनः अदन्तसन्निपातः तथैव वर्तते किल सन्निपातविघातः अत्र नैव जातः अतः सन्निपातपरिभाषाविरोधः प्रकृते नास्ति किल इति प्रश्नः तस्य समाधानमुच्यते अर्थात् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अत्र निर्वाहः न भवति सन्निपातपरिभाषाविरोधः प्रकृते अस्ति एव कथम् इत्युक्तौ अत्र असिद्धत्वम् आरोप्यते अर्थात् दीर्घः कृतः कृते दीर्घे असिद्धत्वम् आरोप्यते अयम् आरोपः कीदृशः आहार्यात्मकः आहार्यारोपः आहार्यं नाम किम् बाधकालीन इच्छाजन्यं ज्ञानम् आहार्यम् अत्र वह्निरस्ति अत्र वह्निः नास्ति अत्र वह्निरस्ति इति इच्छा मे भूयात् इति ज्ञानम् आहार्यात्मकं ज्ञानम् आहार्यारोपः प्रवृत्तौ निवृत्तौ वा नोपयुज्यते अतः आहार्यारोपस्य अकिञ्चित्करत्वेन दीर्घः कृतः कृते दीर्घे भवता असिद्धत्वम् आरोप्यते तथापि अदन्तसन्निपातविघातः अत्र जातः जायमानत्वेन परिभाषाविरोधः अस्त्येव सन्निपातपरिभाषाविरोधः सन्निपातपरिभाषाविरोधसत्त्वात् प्रकृते दीर्घः रामाय इत्यत्र दीर्घः कथं भवति इति आक्षेपः अवशिष्टः पुनः आक्षेपः क्रियते आहार्यारोपः प्रवृत्तौ निवृत्तौ वा तत्र साधकः न भवति इत्युक्तं सत्यं परन्तु अयं लोके प्रवृत्तौ निवृत्तौ वा अकिञ्चित्करत्वम् आहार्यारोपस्य परन्तु शास्त्रे प्रवृत्तिनियामक एव भवति आहार्यारोपः अतः दीर्घः कृतः असिद्धत्वम् आरोप्यताम् असिद्धत्व आरोपः कृतः अतः अदन्तसन्निपातविघातः नास्ति किल इति सन्निपातपरिभाषाविरोधः नास्ति इति आक्षेपः कृतः सन्निपातपरिभाषाविरोधात् इति मूलं वर्तते तदुपरि अयमाक्षेपः तस्य समाधानमुच्यते
सत्यम् तत्र भवता किमुक्तम् असिद्धं बहिरंगम् अंतरंगे इति आहार्यारोपस्य शास्त्रे प्रवृत्तिनियामकत्वम् इत्युक्तं तावत्पर्यन्तम् अंगीक्रियते परन्तु मूले विच्छेदः अंतरंगपरिभाषायाः प्रवृत्तिरेव नास्ति प्रकृति कुतः अंतरंगपरिभाषा कुत्र प्रवर्तते अंतरंगे कर्तव्ये जातस्य समकालप्राप्तस्य बहिरंगस्य असिद्धत्वम् यत्र अंतरंगं कृतं वर्तते तत्र बहिरंगस्य असिद्धत्वं नास्ति तत्र तादृशस्थले बहिरंगस्य असिद्धत्वे प्रमाणं नास्ति प्रकृते दीर्घः कृतः कृते दीर्घे अंतरंगपरिभाषा प्रवर्तते इति वक्तुं न शक्यते इति बहिरंगासिद्धत्वेन परिभाषायाः अप्रवृत्तिः इति यदुक्तं तत् नोचितम् किञ्च आतिदेशिकसन्निपातविघाताभावः अत्र स्वीक्रियते नाम असिद्धं बहिरंगमन्तरंगे रामा या दीर्घः कृतः दीर्घे कृतेपि असिद्धं बहिरंगमन्तरंगे दीर्घस्य कृतस्य दीर्घस्य असिद्धत्वं आरोप्यते नाम पुनः ह्रस्वावस्था संपाद्यते अर्थात् आतिदेशिकसन्निपातविघाताभावः अत्र संपाद्यते असिद्धं बहिरंगमन्तरंगे इति परिभाषा सहकारेण परन्तु आतिदेशिकसन्निपातविघाताभावं स्वीकृत्य यदि सन्निपातपरिभाषायाः अप्रवृत्तिः स्वीक्रियेत तर्हि दोषः वर्तते कुत्र हे गौरी एतत्स्थलं स्वीकुर्मः गौरी संबोधन प्रथमा सु तत्र ह्रस्वः अम्बार्धनद्योर् अम्बार्धनद्योः ह्रस्वः ह्रस्वः कृतः हे गौरी सु एं ह्रस्वात् संबुद्धेः अनेन सूत्रेण संबुद्धेः लोपः संबुद्धेः लोपः कृतः लोपेपि आनुमानिकस्थानिवद्भावः पूर्वमुक्तं बहुवारं तत्र स्थानिवद्भावः द्विविधः दृश्यते कथं श्रौतः स्थानिवद्भावः एवमेव आनुमानिकः स्थानिवद्भावः शब्द अनिच्यत्वं प्रसज्येत तद्वारणाय बुद्धिविपरिणामः ग्राह्यः नाम ईकारान्तबुद्धौ इकारान्तबुद्धिः कार्या इति आनुमानिकस्थानिवद्भावः आनुमानिकस्थानिवद्भावेन सन्निपातः तत्र लभ्यते कुत्र हे गौरी सन्निपातलाभात् अम्बार्धनद्योर्ह्रस्वः इति ह्रस्वनिमित्तविघातकत्वं तस्य नास्ति यथा पूर्वं रामाय इत्यत्र उपपादनं कृतं तुल्ययुक्त्या हे गौरी सु तत्र अम्बार्धनद्योर्ह्रस्वः इत्यनेन ह्रस्वः कृतः परन्तु अत्र एं ह्रस्वात् संबुद्धेः इति संबुद्धिलोपः न प्रवर्तते इति शङ्का कृता कुतः ईकारान्त सन्निपातम् ईकारान्त सु विभक्ति सन्निपातम् निमित्तीकृत्य ह्रस्वः कृतः अयम् ह्रस्वः सु विभक्तेः तत्र संबुद्धि विभक्तिनिमित्तकत्वेन विभक्तिनिमित्तकत्वेन कृतः ह्रस्वः विभक्तेः लोपस्य केन सूत्रेण एं ह्रस्वात् संबुद्धेः तेन सूत्रेण लोपस्य अर्थात् सन्निपातविघातस्य निमित्तं भवितुं नार्हति इति विचिन्त्य किमुक्तम् आनुमानिकस्थानिवद्भावः वर्तते आनुमानिकस्थानिवद्भावेन तत्र सन्निपातः लभ्यते अम्बार्धेति ह्रस्वनिमित्तविघातः नास्ति अतः तत्र सन्निपातपरिभाषायाः अतिव्याप्तिप्रदर्शनं कृतं
तत्र कृण्मेजन्तः इति सूत्रे भाष्ये। एवञ्च सन्निपातपरिभाषायाः अतिव्याप्तिप्रदर्शनपरं यत् कृण्मेजन्तः इति सूत्रस्थं भाष्यं वर्तते तेन भाष्येन साकं विरोधः आपतति। कुतः सन्निपातलक्षणं सन्निपातपरिभाषायाः सन्निपातपरिभाषास्वीकारे अत्र अतिव्याप्तिः भवति इति कृण्मेजन्तः इति सूत्रे भाष्ये उक्तं वर्तते। इदानीम् आनुमानिकस्थानिवद्भावेन गौरी इत्यत्र ईकारान्तविभक्तिसन्निपातः प्रकृते अस्ति एव, अतः आनुमानिकस्थानिवद्भावेन सन्निपातस्य लाभात् अम्बार्थेति ह्रस्वनिमित्तविघात एव नास्ति, परन्तु सन्निपातपरिभाषायाः अतिव्याप्तिप्रदर्शनपरं भाष्यं विरुध्येत। भाष्यं कथं वर्तते? नदी ह्रस्वत्वं सम्बुद्धिलोपस्य अनिमित्तं स्यात्। क्व नदी कुमारी नदी ह्रस्वत्वे कृते एङ्ह्रस्वादिति सम्बुद्धिलोपो न स्यात् इत्युक्तम्। अतः बहिरङ्गासिद्धत्वेन परिभाषायाः अप्रवृत्तिकथनं न युज्यते। प्रकृते ययोः सन्निपातः प्रकृते रामाय, अतः सन्निपातपरिभाषाविरोधात् कथम् अत्र दीर्घस्य प्रवृत्तिः इति आक्षेपः कृतः। अत्र कश्चन विशेषः वर्तते। ययोः सन्निपातः कार्यप्रवृत्तौ निमित्तं वर्तते तयोः उद्देश्यनिमित्तयोः सन्निपातनिमित्तकविधौ, नाम यत् सूत्रं वर्तते तत्र ग्रहणे एव एषा परिभाषा प्रवर्तते इति नियमः नास्ति। सन्निपातलक्षणः ययोः सन्निपातं निमित्तीकृत्य अर्थात् उद्देश्यनिमित्तयोः ग्रहणं तस्मिन् सूत्रे आवश्यकम् इति नियमः नास्ति। यथा उभौ उपात्तौ, एकम् उदाहरणं घेर्ङिति, तत्र घेः घिसंज्ञकस्य ङिति सुपि कार्यं विधीयते, तत्र घेः उद्देश्यं वर्तते ङिति निमित्तमपि वर्तते, उभौ उपात्तौ तथा उभयोः ग्रहणम् इति नियमः प्रकृते सन्निपातपरिभाषाप्रवृत्तौ नास्ति। सर्वत्र उभयोः ग्रहणे एव सन्निपातपरिभाषा प्रवर्तते इति यदि नियमः तर्हि क्वचित् दोषः आगच्छति। दाक्षिः दक्षस्यापथ्यं दाक्षिः, अत इञ् प्रत्ययः, इञ् प्रत्यये प्रत्ययनिमित्तक अङ्गसंज्ञा दक्ष इति, दक्ष इत्यस्य अङ्गसंज्ञा कार्या। परन्तु सा या अङ्गसंज्ञा वर्तते सा अङ्गसंज्ञा सन्निपातपरिभाषया यस्येति च इति अल्लोपः कार्यः, अल्लोपस्य निमित्तं न भवति। कुतः? दक्ष इञ् प्रत्ययः, यस्येति च अल्लोपः कर्तव्यः। परन्तु प्रकृते सन्निपातपरिभाषा विरोधात् कुतः? इञ् प्रत्ययं निमित्तीकृत्य अङ्गसंज्ञा, एषा अङ्गसंज्ञा इञ् प्रत्ययस्य निमित्तस्य इञ् प्रत्ययस्य विघातस्य निमित्तं न भवति, तर्हि अल्लोपः न स्यात् इत्याशङ्क्या भाष्ये अनित्यत्वेन समाधानमुक्तम्। इयं परिभाषा अनित्या, नाम सन्निपातपरिभाषा अनित्या, तदेव समाधानं प्रकृतेऽपि रामाय इत्यत्रापि। उभयोः उपादाने एव इति यदि नियमः स्वीक्रियेत तर्हि यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गम् इति अङ्गसंज्ञासूत्रं, तत्र प्रकृते दक्ष अदन्तस्य अङ्गसंज्ञा, तत्र अदन्तस्य अङ्गसंज्ञा इति किमपि उद्देश्यम् अथवा निमित्तम् उपात्तं वा उभयं गृहीतं वा नास्ति। अतः तेन अस्मात् कारणात्
परिभाषायाः प्रवृत्तेः अभावेन अनित्यत्वेन कुत्र कृण्मेजन्तः इति सूत्रभाष्ये उक्तं किल अनित्यत्वेन समाहितम् अनित्यत्वेन वारणं व्यर्थं स्यात् एवञ्च इयं परिभाषा अनित्या तत्र सूत्रमपि प्रमाणं कष्टाय क्रमणे इत्यादि निर्देशाः वर्तन्ते निर्देशबलात् इयं परिभाषा अनित्या इति ज्ञायते अकृत् सार्वधातुकयोः दीर्घः इति सूत्रेण कष्टाय इति निर्देशाः सङ्गच्छन्ते किल तर्हि कथं तन्निर्देशानां ज्ञापकत्वम् इति पुनः आक्षेपः अर्थात् सन्निपातपरिभाषाविरोधात् यथा सुपि चेति न प्रवर्तते एवम् अकृत् सार्वधातुकयोर्दीर्घः इत्यपि न प्रवर्तते बहुवचने झल्येत् इति बहुवचने झलियेत् अङ्गस्य इति अधिक्रियते अतः अनुवर्तते सुपि इति च अनुवर्तते अतः इति अङ्गस्य विशेषणं तदन्तविधिः ततः अदन्तस्य अङ्गस्य झलि इति अस्ति किल झलि इति सप्तम्यन्तं बहुवचने इति सप्तम्यन्तस्य विशेषणं विशेषणत्वात् यस्मिन् विधिस्तदादावल्ग्रहणे तदादिविधिः झलादौ बहुवचने सुपि परे इत्यर्थः अदन्तस्याङ्गस्य एत्वं रामेभ्यः इत्यादीनि उदाहरणानि अत्र झलीति पदं किमर्थम् इति प्रश्नः कथम् अयं प्रश्नः इत्युक्तौ उतो वृद्धिर्लुकि हलि हलि इति पदम् अनुवर्तते एवञ्च हलादौ बहुवचने सुपि इति व्याख्यानं क्रियते तथा व्याख्यानेन अजादिबहुवचनस्य व्यावृत्तिः भवति अतः हलीति किमर्थं झलि इति किमर्थं हलि इत्येव भवति किल इति प्रश्नः तत्र रामा आम् नुडागमः कृतः रामा नाम् हलादि बहुवचनपरत्वेन एत्वं कुतो न भवति इति प्रश्नः अत एव किमुक्तं झलि किं रामाणां झला हलादि बहुवचनपरत्वेन एत्वं कुतो न भवति झलि इत्युक्तौ झलादि बहुवचनं परत्वेन नास्ति अतः एत्वं वार्यते ह्रस्वान्ताङ्गसन्निपातम् उपजीव्या नुडागमः प्रवृत्तः एवञ्च ह्रस्वान्ताङ्गसन्निपातम् उपजीव्य प्रवृत्तस्य नुडागमस्य तद्विघातकं किं भवति एत्वम् एवञ्च तद्विघातकं यत् एत्वं वर्तते तत्प्रति निमित्तत्वं न सम्भवति कस्य नुडागमस्य अतः न सम्भवति इति सन्निपातपरिभाषया लभ्यते एवञ्च एत्वापत्तिः नास्ति किल झलीति किमर्थं पूर्वं किमुक्तं हलि हलादौ इत्युक्तौ रामा नाम् एत्वं प्रवर्तते इत्युक्तं सन्निपातपरिभाषयैव वारयितुं शक्यते अतः हलि तावन् मात्रं भवतु झलि झल् ग्रहणं किमर्थम् इति शङ्ककस्य आशयः तस्य समाधानम् उच्यते झल् ग्रहणं व्यर्थं सत्यं तद्व्यर्थं सत् किं ज्ञापयति एत्वविषये सन्निपातपरिभाषा न प्रवर्तते इति ज्ञापयति एवञ्च सर्वेषाम् इत्यादौ सन्निपातपरिभाषायाः प्रवृत्तेरभावेन एत्वं सिद्ध्यति सर्व आम् आमि सर्वनाम्नः सुड् सुडागमः अदन्ताङ्गसन्निपातविघातकस्य एत्वस्य अयं सुडागमः निमित्तं न भवति अतः कथं सर्वेषाम् एत्वं कथं भवति इति शङ्कायाः इदानीम् अवकाशः नास्ति एत्वे किं ज्ञापितं सन्निपातपरिभाषा न प्रवर्तते इति किल ज्ञापितं तज्ज्ञापनादेव
बहुवचनग्रहणस्य रामस्य इति फलम् उक्तं वर्तते। नसः स्यादेशः कृतः षष्ठी एकवचनं तां नसि नसामिनात् स्याः स्यादेशः तस्य स्थाने उद्भावेन सुत्वं वर्तते। स्वतः स्य जलादिः अतः एत्वं प्राप्नोति। कुत्र राम स्य एत्ववारणाय बहुवचनग्रहणं, पूर्वं किमुक्तं जल ग्रहणम्, इदानीं बहुवचनग्रहणं। नस् स्य बहुवचनं न भवति अतः अत्र एत्वापत्तिः नास्ति। अन्यथा सन्निपातपरिभाषया एत्वस्य अप्राप्तिः तर्हि बहुवचनग्रहणस्य किं फलं प्रदर्शितं रामस्य इति, तत् प्रदर्शनं असङ्गतं स्यात्। बहुवचने झल्येत्, झल्येत् इति स्थाने झलीक् इति न्यासः भवतु, झल्येत् इति मास्तु, झलीक् इक् कित् भवति, कित्वात् अन्तावयवः। राम भ्यस् एकम् उदाहरणम्, बहुवचने झलीक् अन्तावयवः इक् राम ये भ्यस् आद्गुणः भवतु, रामेभ्यः इष्टं सिध्यति, अतः बहुवचने झलीक् इति न्यासः कुतः न कृतः इति प्रश्नः। समाधानमुच्यते, बहुवचने झलीक् इक् इति पदम् उत्तरसूत्रे ओसि च तत्रापि अनुवर्त्येत। तर्हि ओसि परे अजन्तस्याङ्गस्य इक् भवति इत्यर्थः स्यात्। तर्हि को वा दोषः, द्रष्टव्यम् एकवारम्। ज्ञानशब्दः बहुवचनं, षष्ठी बहुवचनं, ओस् प्रत्ययः ज्ञानयोः। इदानीं ज्ञाना ओस्, ओसि च एत्वं कार्यं, परन्तु एत् नास्ति, इक्। तर्हि इक् कृतः ज्ञाना ई ओस्। एवं स्थिते अन्तरङ्गमपि गुणम् आद्गुणः, अन्तरङ्गमपि गुणं बाधित्वा वार्णादाङ्गं बलीयः आङ्गस्य बलवत्त्वं। तर्हि युकोचि विभक्तौ अनेन सूत्रेण नुमागमः प्रसज्येत। अजादौ विभक्तौ परे इगन्तस्याङ्गस्य नुमागमः, प्रकृते नुमागमः प्रसज्येत, अयं दोषः। अतः बहुवचने झलीक् इति न्यासः न कृतः। भवतु बहुवचने झलीट् इति न्यासः भवतु, इट् टित् भवति, टित्वात् आद्यवयवः, इगन्ताङ्गत्वं नास्ति, अतः ज्ञानयोः इत्यत्र नुमापत्तिः नास्ति इत्युक्तौ अन्यत्र दोषः वर्तते। कुत्र सम्बुद्धौ च इति उत्तरसूत्रेऽपि इट् इति पदम् अनुवर्त्येत। तर्हि आपः सम्बुद्धौ परे कः भवेत्? इट् इति सूत्रार्थः स्यात्। तर्हि को वा दोषः? गङ्गा शब्दः सुप्रत्ययः, गङ्गा सु, तत्र गङ्गा सु। इदानीं किं कार्यम् इत्युक्तौ इट् इति अस्ति किल, इट् यदि, इट् यदि अस्ति तर्हि किं स्यात् गङ्गा सु? सम्बोधनप्रथमा एकवचनं हे गङ्गे इति रूपम्। अत्र गङ्गाशब्दात् सम्बोधनप्रथमायाम् एकवचनम्, एकवचने तत्र इट् भवदक्तरीत्या सम्बुद्धौ च उत्तरसूत्रेऽपि एत् इत्यस्य अनुवृत्तिः नास्ति, किन्तु इट्, इट् कृतः टित्वात् आद्यवयवः गङ्गा ये स्।
तर्हि आद्गुणः गुणस्य स्थानिवत्वे एङन्तात् परत्वं नास्ति। गङ्गायि गुणः कृतः तस्य स्थानिवत्वे एङन्तात् परत्वाभावेन एङ्ह्रस्वात् सम्बुद्धेः इति सम्बुद्धिलोपः न स्यात्। अयमेकः दोषः। इटाव्यवधानेन हल्न्याभ्यो दीर्घात् श्रुतिस्य वृत्तं हल्। अनेन सूत्रेण सुलोपः न भवेत्। अतः इख् इट् इति वा नोक्तम्। रामात् रामात् तत्र किमुक्तं प्रक्रियानिरूपणसन्दर्भे मूले ज्यस्त्वम् इत्युक्त्वा ततः वावसाने इति सूत्रं व्याख्यातं मूले। तर्हि ज्यस्त्वं वावसाने तर्हि को वा अर्थः आगच्छति? ज्यस्त्वे कृते तदनन्तरं वावसाने इति चर्त्वम् इत्यर्थः आगच्छति। परन्तु मनोरमायां प्रक्रियानिरूपणे कस्य तच्छिवः प्रक्रियानिरूपणे किमुक्तं ज्यस्त्वं प्रति अवसाने चर्त्वस्य अपवादत्वात् इत्युक्तं। ज्यस्त्वं प्रति अवसाने चर्त्वस्य नाम वावसाने इत्यस्य अपवादत्वात्। अनेन प्रागुक्तवचनेन विरोधः अनयोः परस्परं विरोधः आगच्छति किल इति प्रश्नः। समाधानमुच्यते। शेखरकृत प्रतिपादितं वर्तते बाधित्वेति शेषः इति। ज्यस्त्वं वावसाने अर्थात् ज्यस्त्वं बाधित्वा वावसाने इति चर्त्वं। कदाचित् ज्यस्त्वचर्त्वे इति पाठः वर्तते। ज्यस्त्वचर्त्वे ज्यस्तञ्च चर्त्वञ्च ज्यस्त्वचर्त्वे इति द्वन्द्वो वा न, पुनः दोषः आपतति। तर्हि कथं समन्वयः कार्यः? ज्यश् तु अचर्त्वे वावसाने इति चर्त्वं वैकल्पिकं, चर्त्वाभावपक्षे ज्यस्त्वम् इत्यर्थः। ह्रस्वनद्यापोनुट् ह्रस्वनद्यापः ह्रस्वश्च नदी च आप्च तत्र ह्रस्वनद्यापः समाहारद्वन्द्वात् दिग्योगलक्षणा पञ्चमी। ह्रस्वनद्यापः इति प्रथमा बहुवचनान्तं वा इति संशयः स्यात्। दिग्योगलक्षणा पञ्चमी ह्रस्वनद्याप् ततः पञ्चम्यां ह्रस्वनद्यापः पञ्चम्येकवचनं। पञ्चमी केन सूत्रेण? दिग्योगलक्षण अन्यारादितरर्थ इतरर्थे दिगञ्चूत्तरपदा जाहि युक्ते दिक्शब्देन योगे पञ्चमी विभक्तिः विधीयते। अत्र पूर्वशब्दो वा परशब्दो वा इत्युक्तौ परस्य तस्मादित्युत्तरस्य परस्य इत्यस्य अध्याहारः आमि इत्यनुवर्तते। ह्रस्वनद्यापः पञ्चम्यन्तं पदम्, आमीति सप्तम्यन्तं पदम्। तर्हि तस्मादित्युत्तरस्य वा तस्मिन्निति निर्दिष्टे पूर्वस्य वा इति संशयः। पञ्चमी निर्देशे उभयनिर्देशे पञ्चमी निर्देशः बलवान् इति परिभाषा। एवञ्च पञ्चमी निर्देशस्य बलवत्वम्, अतः सप्तमी निर्देशः सप्तम्यन्तं षष्ठ्यन्तत्वेन विपरिणतं भवति। ह्रस्वनद्यापः इति तत्र आमि आमः ह्रस्वनद्यापः इति पञ्चम्यन्तत्वं तत्र प्रमाणं किम्? ह्रस्वनद्यापः इति पञ्चम्यन्तं तस्य पञ्चम्यन्तत्वे किं प्रमाणम् इत्युक्तौ नामीति उत्तरसूत्रमेव प्रमाणम्। राम आम् नुडागमः कृतः, राम नाम दीर्घः अत्र कर्तव्यः। केन सूत्रेण दीर्घः कर्तव्यः? नामि इति सूत्रेण दीर्घः कर्तव्यः। ह्रस्वनद्यापः इति यदि षष्ठ्यन्तं भवति तर्हि ह्रस्वान्तस्य नुटि ह्रस्वान्तस्य नुडागमः ह्रस्वनद्यापः
ह्रस्वान्तस्य नुटि नाम परत्वं नास्ति तर्हि नामीति असंगतं स्यात् ह्रस्वात् ह्रस्वान्तात् परस्य आमः इत्येव वक्तव्यम्। अनन्तरं आम् आम् इति षष्ठी बहुवचनम्, अन्योपि वर्तते परन्तु अत्र षष्ठी बहुवचनम्। ने राम नद्याम नेभ्यः स च आम् अत्र न गृह्यते। एवं किमेत्तिङव्यय तेन सूत्रेण आमु आमुः सोपि अत्र न गृह्यते, स च उकारानुबन्धकः। एवं कास्प्रत्ययादाममन्त्रे लिटि इति आमः अपि अत्र ग्रहणं नास्ति, कुतः फलं नास्ति। अतः आम् षष्ठी बहुवचनम्। राम तत्र अदन्तः भवतु अकारान्तः नुटं बाधित्वा नित्यत्वात् अतो लोपः। यदि इगन्तः तर्हि गुणः भवति। नेराम इति आमः अत्र ग्रहणं नास्ति, कुतः नास्ति, याडादिभिः बाधितत्वेन नुटः अप्रवृत्तिः। केचित्तु ह्रस्वनद्यापो नुट् इति सूत्रे ह्रस्वग्रहणं न कर्तव्यम् एवं वदन्ति। योगविभागः ह्रस्वनद्यापः इति एकः योगः, नुट् अपरः योगः। नुट् इति सामान्यसूत्रेणैव सिद्धे, नद्यापः इति किमर्थं पुनः नियमाय कल्पते। कथं नियमः? दीर्घात् परस्य आमः यदि नुट् स्यात् तर्हि नद्यापः परस्यैव इति नियमः। नियमस्य फलं किं? वातप्रमी शब्दः आम् प्रत्ययः अत्र दीर्घान्तः। दीर्घात् परस्य आमः नुट् तर्हि नद्यापः परस्यैव इति नियमः किल। अत एव वातप्रम्याम् अत्र नुडागमस्य प्रसक्तिः नास्ति। नुट् इति सामान्यसूत्रेण सिद्धे, योगविभागः षट्चतुर्भ्यश्च इत्यस्य वैयर्ज्यम्, अतः पुनः तत्र हलन्ताच्चेत् षट्चतुर्भ्य एव इति नियमः पुनः तत्र। एवञ्च हलन्ते लिहादिषु, हलन्तेषु लिहादिषु नुडापत्तिः दोषः नास्ति, अतः ह्रस्वग्रहणं किमर्थम् इति प्रश्नः। ह्रस्वग्रहणं न कार्यम् इति केषाञ्चिन्मतम् उक्तं किल, तस्य समाधानमुच्यते। स्त्रीलिङ्गानां चेत् तर्हि नद्याप एव, एवं विपरीतनियमोऽपि कर्तुं शक्यते। तादृशविपरीतनियमकरणे इष्ट असिद्धिः भवति, अतः नियमपरतया व्याख्यानं न युक्तं। विनिगमकाभावात् एवमेव कार्यम् इति वक्तुं न शक्यते, अतः ह्रस्वग्रहणम् आवश्यकम्। ह्रस्वपदम् अकृत्वा यदि नुट् नद्यापः इति न्यासः क्रियते तर्हि मतीनां तत्र नुडागमः न भवेत्, अयं दोषः। अतः ह्रस्वनद्यापो नुट् इति सूत्रं वरम्, एवमेव कर्तव्यम्।